एकदा मुनयः सर्वे सर्वलोकहिते रता सुरम्येनैमिषारण्ये गोष्ठीं चक्रुर्मनोरमां तदन्तरे ततत्तेजा व्यासशिष्या महायशा सूतः शिष्यगणैर्युक्तः समायातो हरिं स्मरन् सूतं चापि समालोक्य सर्वशास्त्रार्थपारगं मुनयः सर्वे समुत्तस्थुः शौनकाद्यास्तबोधना सोऽपि तान् सहसा भक्त्या मुनीन् परमवैष्णवान् ननाम दण्डवद्भूमौ सर्वधर्मविदाम्बरः वरासने महाबुद्धिः स्वर्दैत्यैर्मुनिसत्तमैः उवास सदसोर्मध्ये सर्वैः शिष्यगणैर्वृतः तत्रोपविष्टं तं सूक्तं शौनको मुनिसत्तमः बद्धञ्जलिरिमिं वाचं पप्रच्छ विनयान्वितः महर्षे वद सर्वज्ञ कलिकाले समागते केनोपायेन भगवन् हरिभक्तिर्भवेन्नृणां कलौ सर्वे भविष्यन्ति पापकर्मपरायणा वेदविद्याविहीनाश्च तेषां श्रेयः कथं भवेत् कलावन्नगताः प्राणा लोकाः स्वल्पायुषास्तथा निर्धनाश्च भविष्यन्ति नानापीडाप्रपीडिता प्रयाससाध्यं सुकृतं शास्त्रेषु प्रथितं द्विज तस्मात् कोऽपि करिष्यन्ति कलौ न सुकृतं जनाः सुकृतेषु विनिष्टेषु प्रवृत्ते पापकर्मणि सर्वेषां प्रलयं सर्वे गमिष्यन्ति दुराशया स्वल्पश्रयैर्मैरल्पवित्तैरल्पकालैश्च सत्तमः यथा भवेन्महत्पुण्यं तथा कथय सूतज्ञः यस्योपदेशतः पुण्यं पापं वा कुरुते जनः स तद्भागी भवेन्मर्त्य इति शास्त्रेषु निर्णयः पुण्योपदेशो सदयः कैतवैश्च विवर्जितः अपापापो न विरोधी च चत्वारः केशवोपमा ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेक्षते ज्ञानरत्नैश्च युक्तो यः परसन्तोषकृन्नरः स तु ज्ञेयः समप्रेण नररूपधरो हरि व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते त्वमेव मुनिशार्दूल वेदाङ्गपारगः त्वदृतेन हि वक्तान्यो यतस्त्वं व्यासशिक्षत सूत उवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवोऽग्रणः यतः समस्तलोकानां हितमिच्छसि सर्वदा शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते नारदेनैव सम्प्रोक्त भगवन् कमलापतिः सुरर्ष्ये यथैवाह तच्छृणुध्वं समाहिता। ओम इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रतकथायां प्रथमोऽध्यायः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः तत्र दृष्ट्वा जनाः सर्वे नानाक्लेशसमन्विता नानायोनिसमुत्पन्ना क्लिश्यन्ते पापकर्मभिः केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति सञ्चिन्त्य मनसा विष्णुलोकं गतस्तदा तत्र नारायणं देवं शुक्लवर्णं तच्चतुर्भुजं शङ्खचक्रधरं देवं वनमालाविभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नारद उवाच नमस्ते वाङ्मनोतीतरूपायान्तनन्तशक्तये
आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत श्रीभगवानुवाच किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते नारदुवाच मृत्युलोके जनाः सर्वे नानाशोकसमन्विता नानायोनिसमुत्पन्ना क्लिश्यन्ते पापकर्मभिः तत्कथं समयेन्नाथ लघूपायेन तद्वद् तत्सर्वं श्रोतुमिच्छामि कृपास्ति यदि ते मयि श्रीभगवानुवाच साधु पृष्ठं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते व्रतमस्ति महत्पुण्यं स्वर्गे मर्त्ये च दुर्लभं तव स्नेहान्मया विप्र प्रकाशः क्रियते अधुना सत्यनारायणस्यैव व्रतं सम्यग्दिवागत कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमवाप्नुयात् तच्छ्रुत्वा भगवद्वाक्यं नारदः पुनरब्रवीत् नारदुवाच किं फलं किं विधानं च कृतं केन च तद्व्रतं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं हि तद्व्रतं श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्यविवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन्निधन्ये मर्त्यो भक्तिश्रद्धसमन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे बान्धवैर्ब्राह्मणैश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तिदो दद्यात् सपादं भक्तिसंयुतम् रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा प्रसादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत् विप्राय दक्षिणां दत्त्वा कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्राय प्रतिपादयेत् प्रसादं भक्षयेत् भक्त्या नृत्यगीतादिकं चरेत् ततश्च स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेद्रुतं विशेषतः कलियुगे नान्योपायोऽस्ति भूतले कथां सम्यक् प्रवक्ष्यामि कृतं येन पुरा मुने काश्चित् काशीपुरे रम्ये हासीद्विप्रोतिनिर्धनः क्षुधा तृष्णाकुलो भूत्वा नित्यं बभ्रामभूतले दुःखितं ब्राह्मणः दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपेण पप्रच्छ द्विजमादरात् किमर्थं भ्रमसे विप्र महीं नित्यं सुदुःखित तत्सर्वं श्रोतुमिच्छामि कथ्यतां यदि रोचते विप्र उवाच ब्राह्मणो दरिद्रोऽहं भिक्षार्थं वै भ्रमे महीं उपायं यदि जानासि कृपया कथय प्रभो वृद्धब्राह्मण उवाच सत्यनारायणो देवो वाञ्छितार्थफलप्रदः तस्य त्वं द्विजशार्दूल कुरुष्व व्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विधानं च व्रतस्यापि विप्रायाभाष्य यत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत ततः प्रातः करिष्यामि व्रतं मनसि निश्चितम् इति सञ्चित्य विप्रोऽसौ रात्रौ निद्रां न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायणव्रतं
करिष्ये इति संकल्प्य भिक्षार्थमदमद्विजः तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान्। तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरेत्। सर्वदुःखैर्विनिर्मुक्तः सर्वसम्पत्समन्वितः स बभूव द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः। ततः प्रभृतिकाले च मासी मासी कृतं व्रतं। श्रीभगवानुवाच एवं नारायणस्येदं व्रतं ज्ञात्वा द्विजोत्तमः सतानन्दब्राह्मणस्य कुटुम्बैः सह पूजनं सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमवाप्नुयात्। व्रतं चेदं यदा विप्रा पृथिव्यां सञ्चरिष्यति तदैव सर्वदुःखं च मनुजस्य विनश्यति। इति श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां द्वितीयोऽध्यायः।